अथाष्टचत्वारिंशः सर्गः। एवम् ब्रुवत्याम् सीतायाम् संरब्धः परुषम् वचः ललाटे भ्रुकुटिम् कृत्वा रावणः प्रत्युवाचः भ्राता वैश्रवणस्याहम् सापत्नो वरवर्णिनी रावणो नाम भद्रम् ते दशग्रीवः प्रतापवान् यस्य देवाः स गन्धर्वाः पिशाचपतगोरगाः विद्रवन्ति सदा भीता मृत्योरिव सदा प्रजाः येन वैश्रवणो भ्राता वैमात्रः कारणान्तरे द्वन्द्वमासादितः क्रोधाद्रणे विक्रम्य निर्जितः मद्भयार्तः परित्यज्य स्वमधिष्ठानमृद्धिमत् कैलासम् पर्वतश्रेष्ठमध्यास्ते नरवाहनः यस्य तत्पुष्पकम् नाम विमानम् कामगम् शुभम् वीर्यादावर्जितम् भद्रे येन यामि विहायसम् मम सञ्जातरोषस्य मुखम् दृष्ट्वैव मैथिली विद्रवन्ति परित्रस्ताः सुराः शक्रपुरोगमाः यत्र तिष्ठाम्यहम् तत्र मारुतो वातिशङ्कितः तीव्रांशुशिशिरांशुश्च भयात् सम्पद्यते दिवि निष्कम्पपत्रास्तरवो नद्यश्च स्तिमितोदकाः भवन्ति यत्र तत्राहम् तिष्ठामि च चरामि च मम पारे समुद्रस्य लङ्का नाम पुरी शुभा सम्पूर्णा राक्षसैर्घोरैर्यथेन्द्रस्यामरावती प्राकारेण परिक्षिप्ता पाण्डुरेण विराजिता हेमकक्ष्या पुरी रम्या वैदूर्यमयतोरणा हस्त्यश्वरथसंवादा तूर्यनादविनादिता सर्वकामफलैर्वृक्षैः सङ्कुलोद्यानभूषिता तत्र त्वम् वस हे सीते राजपुत्रि मया सह न स्मरिष्यसि नारीणाम् मानुषीणाम् मनस्विनी भुञ्जानामानुषान् भोगान् दिव्यांश्च वरवर्णिनी न स्मरिष्यसि रामस्य मानुषस्य गतायुषः स्थापयित्वा प्रियम् पुत्रम् राज्ये दशरथो नृपः मन्दवीर्यस्ततो ज्येष्ठः सुतः प्रस्थापितो वनम् तेन किम् भ्रष्टराज्येन रामेण गतचेतसा करिष्यसि विशालाक्षि तापसेन तपस्विना रक्ष राक्षसभर्तारम् कामय स्वयमागतम् न मन्मथ शराविष्टम् प्रत्याख्यातुम् त्वमर्हसि प्रत्याख्याय हि माम् भीरुपश्चात्तापम् गमिष्यसि चरणेनाभिहत्येव पुरूरवसमुर्वशी अङ्गुल्यानसमो रामो मम युद्धे समानुषः तव भाग्येन सम्प्राप्तम् भजस्व वरवर्णिनी एवमुक्ता तु वैदेही क्रुद्धा संरक्तलोचना अब्रवीत् परुषम् वाक्यम् रहिते राक्षसाधिपम् कथम् वैश्रवणम् देवम् सर्वदेव नमस्कृतम् भ्रातरम् व्यपदिश्यत्वमशुभम् कर्तुमिच्छसि अवश्यम् विनशिष्यन्ति सर्वे रावणराक्षसाः येषाम् त्वम् कर्कशो राजा दुर्बुद्धिरजितेन्द्रियः अपहृत्य शचीम् भार्याम् शक्यमिन्द्रस्य जीवितुम् न हि रामस्य भार्याम् मामानीय स्वस्तिमान् भवेत् जीवेच्चिरम् वज्रधरस्य पश्चाच्छचीम् प्रदृश्या प्रतिरूपरूपा न मादृशीम् राक्षसदर्शयित्वा पीतामृतस्यापि तवास्ति मोक्षः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 48 सर्गः।